नमस्कार श्रोते हो संकटनाशन गणेश स्तोत्राचे रोज अकरा पाठ केले असता सर्व विघ्ने दूर होतात विद्यार्थ्यांना विद्या, विद्या प्राप्त होते स्तोत्राच्या पाठासोबतच अभ्यास पण करायचा हा विद्या प्राप्त होते म्हणजे ग्रहणशक्ती व वा स्मरणशक्ती वाढते पुत्राची इच्छा मनात असेल तर पुत्र प्राप्ती होते पण नित्यात अकरा पाठ म्हणून किंवा एकाग्र चित्ताने ऐकून पूर्ण करावे अत एकोया स्तोत्र सङ्कटनाशं गणेशस्तोत्र नारदौ वाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासस्मरे नित्यम् आयुक्कामार्थसिद्धये प्रथमं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्रचतुर्थकं लम्बोधरं पञ्चमञ्च षष्टं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं बालचन्द्रञ्च दशमं तु विनायकम् एकादशं गणपति द्वादशे तु गजाननं द्वादशे तानि त्रिसन्धेयप्पठे नरः न च विघ्नवयन्तस्य सर्वसिद्धिकरं प्रभो विद्यार्थीलभते विद्या धनार्थी लभते धनं लभते पुत्रा मोक्षार्थी लभते गतिं जपेत गणपतिस्तोत्रं षड्भिर्मासं फलं लभे संवत्सरेण च लभते नात्र संशयः अष्टोभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्यान् भवेत् सर्वा गणेशस्य प्रसादतः इति श्रीनारदपुराणे सङ्कटनाशनगणेशस्तोत्र श्रीगणेशार्पणमस्तु नमः नारदो उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासस्मरे नित्यम् आयुक्कामार्थसिद्धये प्रथमं वक्रतुण्डञ्च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्रचतुर्थकं लम्बोधरं पञ्चमञ्च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमम् नवमं बालचन्द्रञ्च दशमं तु विनायकम् एकादशं गणपति द्वादशे तु गजानन द्वादशे तानि नामानि त्रिसन्धेयः नरः न च विघ्नवयन्तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्या धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिस्तोत्रं षड्भिर्मासं फलं लभे संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टोभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः तस्य विद्यान् भवेत् सर्वा गणेशस्य प्रसादतः इति श्रीनारदपुराणे सङ्कटनाशनगणेशस्तोत्र श्रीगणेशार्पणमस्तु